प्राच्य मह इतिहास। इतिहास రికార్డ్ स्टार्ट। చేయలేదా మేడం? నా పేరు వితిహాస్, మా నాన్న పేరు విఎస్ రామకృష్ణ, మా అమ్మ పేరు వి కోమల. నేను సిక్స్త్ క్లాస్ చదువుతున్నాను. మా మేడం పేరు మల్లేశ్వరి మేడం. స్టార్ట్ చేయనా మేడం? स्टार्ट से इतिहास। ఓం శ్రీ బ్రహ్మణే నమః. అథ సప్తదశోऽధ్యాయः శ్రద్ధాత్రయోగः। అర్జున ఉవాచ ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण तत्त्वमाहोरजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा येनां सा स्वभावज सात्विकी राजसी चैव तामसी चेत् तां शृणु सत्त्वानुरूपा सर्वस्याम्। श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषः यो यच्छ्रद्धः स एव सः त्यजन्ते सात्विका देव यक्षरक्षांसि राजसाः प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्रामचेतसः मां चैमां शरीरस्थं तान् विद्यासुरनिश्चयान् आहारस्त्वपि सर्वस्य द्विविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु आयुःसत्त्वबलारोग्य सुखप्रीतिवर्धनाः तस्य यथा स्थिरा हृदयाः आहाराः सात्विकप्रियाः कट्वां ललवना तृष्णा तीक्ष्णरूक्षविदाहिनः आहारा राजसस्येष्टाः दुःखशोकामयप्रदाः यातयामं गतरसं पूज्यपरिचितं चेत् उच्छिष्टमपि च मेध्यं भोजनं तामप्रियम् आकाङ्क्षिभिर्यज्ञः विधिष्टो य युज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः अभिसन्धाय च फलं दम्भार्थमपि चैव यत् युज्यते भरतश्रेष्ठ तयज्ञं विद्धि राजसं विधिहीनं सृष्टान्नं मन्त्रहीनं दक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवद्विजगुरुप्रज्ञा भोजनं शौचमार्जवम् ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रेहितं चेत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते मनःप्रसादः सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपोमानसमुच्यते श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसञ्चलमध्रुवम् मूढग्रहेणात्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसमुदाहृतम् दातव्यमिति यद्दानं दीयते उपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतम् यत् प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसंस्मृतम् आदेशकाले यद्दानम् आदेशकाले यद्दानं दीयते अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदाहृतम् ॐ तत्सदिति निर्देशः ब्रह्मणस्त्रिविधस्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा तस्मादो नित्यदाहृत्य यज्ञदानतपः क्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनाम् तदित्यनभिसन्धाय फलं यज्ञतमः क्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे सद्भावे सदित्येतत्र युज्यते प्रशस्ते कर्मणि तथा सच्छब्दः पार्थ युज्यते यज्ञे तपसि दाने च सदिति चोच्यते कर्म चेदित्थीयं तदित्येवाभिधीयते अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं चेत् असदित्युच्यते पार्थ न च तत्रेत्यनो इह ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु
ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रद्धात्रय भावयोगो नाम सप्तशोऽध्यायः। జై గురుదత్త ఇతిహాస్ చాలా బాగా చెప్పావు. 22వ శ్లోక ఒక్కటి కొంచెం చూసుకుంటే రెండో పాదం కొంచెం మిస్ అయింది, మళ్ళీ తీసుకున్నాం. 22వ శ్లోక ఒక్కటే కొంచెం చూసుకోవాలి అంతే. చాలా బాగా చెప్పావు. జై గురుదత్త.